अद्यतन पञ्चाङ्गं विश्वावसु संवत्सरः दक्षिणायनं शरदृतुः भाद्रपदमासः कृष्णपक्षः एकादशी पुष्यनक्षत्रं बुधवासरः सूक्तिः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः Laziness is the greatest enemy residing within the human body. अद्यतन कथा विद्यायाः महत्त्वम् एकस्मिन् नगरे रामः सोमः इति मित्रद्वयं वसति रामः विद्याम् इच्छति सोमः धनम् इच्छति एकदा मित्रद्वयं विदेशं गच्छति रामः तत्र विद्याभ्यासं कृतवान् सोमः धनसम्पादनं कृतवान् अनेकानि वर्षाणि गच्छन्ति मित्रद्वयं स्वनगरम् आगच्छति मार्गे चोराः आगच्छन्ति सोमस्य धनं हरन्ति अनन्तरं मित्रद्वयं नगरम् आगच्छति नगरे एव महाराजः अपि अस्ति सः मित्रद्वयं पश्यति अनन्तरं विद्यावन्तं रामम् आह्वयति त्वं मन्त्रिस्थाने तिष्ठ इति वदति रामः मन्त्री अभवत् सोमः विद्याविहीनः अतः सः जीवनार्थं रामस्य सेवकः अभवत् कथा अवगता वा प्रश्नाः रामः किम् इच्छति रामः किम् इच्छति कः धनम् इच्छति कः धनम् इच्छति मित्रद्वयं कुत्र गच्छति मित्रद्वयं कुत्र गच्छति रामः सोमः च किं करोति रामः सोमः च किं करोति राजा रामं किं वदति राजा रामं किं वदति